शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे